अथ षोडशोऽध्यायः। सूत उवाच ततः परीक्षिद्विजवर्यशिक्षया महीं महाभागवतः शशासः यता हि सूत्याम् अभिजातकोविदाः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनयाम् उपयेम इरावतीम् जनमेजयादींश्चतुरस्तस्यामुत्पादयत्सुतान् आजहाराश्वमेधां स्त्रीन् गङ्गायां भूरि दक्षिणान् शारद्वतं गुरुं कृत्वा देवायत्राक्षिगोचराः निजग्राहौजसा वीरः कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घ्नन्तं गोमिथुनं पदा शौनक उवाच कस्य हेतोर्निजग्राह कलिं दिग्विजये नृपः नृदेव छिन्नधृक्शूद्रकोऽसौ गाम्यः पदाहनत् तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथवास्य पदाम्भोज मकरन्दलिहां सतां किमन्यैरसदालापैः आयुषो यदसद्व्ययः क्षुद्रायुषां नृणामङ्ग मर्त्यानां ऋतमिच्छताम् इहोपहूतो भगवान् मृत्युश्चामित्रकर्मणि न कश्चिन्म्रियते तावत् यावदास्तैहान्तकः एतदर्थं हि भगवान् आहूतः परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतं वचः मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवा च व्यर्थकर्मभिः सूत उवाच यदा परीक्षित् कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्ताम् अनतिप्रियां ततः शरासनं संयुगशौण्डिराधदे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथाश्वद्विपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरान् कुरून् किं पुरुषादीनि वर्षाणि विजित्य जगृहे बलिं तत्र तत्रोपशृण्वानः स्वपूर्वेषां महात्मनां प्रगीयमाणं च यशः कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रातम् अश्वत्थाम्नोऽस्त्र तेजसः स्नेहं च वृष्णिपार्तानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रीत्युज्जृम्भितलोचनः महाधनानि वासांसि ददौ हारान् महामनाः सारथ्यपारशदसेवनसख्यदौत्य वीरासनानुगमनस्तवन प्रणामान् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोः भक्तिं करोति नृपतिः चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहं नातिदूरे किलाश्चर्यं यदासीत् तन्निबोध मे धर्मः पदैकेन चरन् विच्छायामुपलव्यगां पृच्छति स्माश्रुवदनां विवत्सामिव मातरम् धर्म उवाच कच्चिद्भद्रे नामयम् आत्मनस्ते विच्छायासि म्लायते षण्मुखेन आलक्षये भवतीम् अन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मैकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहोसुरादीन् हृतयज्ञभागान् प्रजावुतस्मिन्मगवत्यवर्षति अरक्ष्यमाणाः स्त्रियवुर्विबालान् शोचस्यतो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलाग्र्यान् किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वातैरवरोपितानि
इतस्ततो वाशनपानवासः स्नानव्यवायोन्मुखजीवलोकम् यद्वम्पते भूरिभरावतार कृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि इदं ममाचक्ष्वतवाधिमूलम् वसुन्धरे येन विकर्षितासि कालेन वाते बलिनां बलीयसा सुरार्चितं किं हृतमम्भसौभगम् धरण्युवाच भवान् हि वेद तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भिर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया क्षान्तिः त्यागः सन्तोषार्जवम् शमोदमस्तपः साम्यम् तितिक्षोपरतिश्रुतम् ज्ञानं विरक्तिरैश्वर्यम् शौर्यं तेजोबलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः धैर्यं मार्दवमेव च प्रागल्भ्यं प्रश्रयशीलं सहवोजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानो अनहङ्कृतिः एते चान्ये च भगवन् नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतम् शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमम् देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतितं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीस्ववासम् अरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीनत्यरोच उपलभ्य ततो विभूतिम् लोकान् समां व्यसृजत् उत्स्मयतीं तदन्ते यो वै ममातिभरम् आसुरवंशराज्ञाम् अक्षौहिणीशतम् अपानुदत् आत्मतन्त्रः त्वां दुस्तमूनपदम् आत्मनि पौरुषेण सम्पादयन् यदुषुरम्यम् अबिभ्रदङ्गम् कावासहेतविरहम् पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यम् समानमहरन् मधुमानिनीनाम् रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवम् कथयतोः पृथिवीधर्मयोस्तदा परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे षोडशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।